ओम श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हृदिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लकारार्थप्रकरणम् एतावता पठितवन्तः। गतपाठः अस्य प्रकरणस्य सम्पन्नश्च। अन्तिमः एकादशः पाठः अस्य प्रकरणस्य अस्माकं क्रमे तत्र प्रवृत्तः अभूत्। तत्र अस्माभिः तावत् क्रियासमविहारे लोटलोटो ह्यस्वौ च तद्भ्रमोः समुच्चयेऽन्यतरस्यां यथा विध्यनप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य इति एतेषां सूत्राणाम् उदाहरणानि चर्चितानि। अवशिष्टा चर्चा नाम एतत् सूत्रचतुष्टयसम्बद्धः अवशिष्टा या चर्चा सा चर्चा पूर्तिं प्रति नीता। तत्र समुच्चये सामान्यवचनस्य इत्यस्य यदुदाहरणं दृष्टं यत् समुच्चये तु सत्तून् पिब धानाः स्वाद अथवा खाद इति अभ्यवहरति। तदनन्तरम् अन्नं भुङ्क्ष्व दाधिकम् आस्वादय इति अभ्यवहरते। तद्ध्वमोऽस्तु पिबत खादत इति अभ्यवहरत। भुङ्ध्वम् आस्वादयध्वम् इति अभ्यवहरध्वम्। पक्षे हि स्वौ इति यत् पठितं तत्र उक्तं यत् अत्र समुच्चीयमानविशेषाणाम् अनुप्रयोगार्थेन सामान्येन अभेदेन अन्वयः इति। अभेदान्वयः अत्र भवति इत्युक्तं। ततः पक्षे प्रकृते सक्तून् पिबति, धानाः खादति इति अपि भवति। यतः समुच्चयेऽन्यतरस्याम् इति तत्र अन्यतरस्याम् अर्थात् विकल्पः तत्र उक्तः इति। ततः अन्नं भुङ्क्ते इत्यपि भवति, दाधिकम् आस्वादयते इत्यपि भवति इति तत्र पठितं। ततः परं तत्र समुच्चयेऽन्यतरस्याम् इत्येतस्य तत्र उदाहरणपरतया माघकाव्यस्य एकः श्लोकः तत्र पठितः। तत्र पुरीम् अवस्कन्दलुनीः नन्दनं मुषाणरत्नानि हरामराङ्गनाः विगृह्य चक्रे नमुच्चिद्विषा बलीय इत्थम् अस्वास्थ्यम् अहर्दिवन् दिवः। बली रावणः एवमेवं तत्र पुरीम् अवस्कन्द लुनीः मुषाण हर इति सर्वत्रापि भूतार्थः एव वर्तते, लोडर्थस्तु नास्ति। यतः सर्वलकारापवादः लोडद्रविहितः वर्तते इत्युक्तम् इति व्याख्यातं। नाम एतावता विवेचनेन अयं श्लोकः अपि अत्र अस्माभिः व्याख्यातः अभूत् इति तत्र उक्तं। ततः तत्र उक्तम् अवस्कन्दनलवनादिरूपा भूतानद्यतनपरोक्षा एककर्तृका अस्वास्थ्यक्रिया इत्यर्थः। तत्र वाक्य नाम श्लोकबोधः अपि कारितः, अभेदान्वयवपि प्रदर्शितः। ततः इह पुनः चस्कन्द इत्यादिः अर्थः इति व्याख्यानं भ्रममूलकमेव। ये शास्त्रं न जानन्ति ते इत्थम् अत्र भ्रमे पतन्ति इति। द्वितीयसूत्रे क्रियासमविहारे इत्यस्य अननुवृत्तेः लोडन्तस्य द्वित्वापत्तेश्च। नाम अन्यथा
लोडन्तानाम् एतेषां द्वित्वमपि खलु स्यात् इति भावः, परन्तु तथा न दृश्यते इति अस्ति। अतः समविहारार्थः, क्रियासमविहारार्थः अत्र नास्ति इति। ततः उक्तं पुरीम् अवस्कन्द इत्यादि मध्यमपुरुषैकवचनमित्यपि केषाञ्चित् भ्रम एव। पुरुषवचनसंज्ञे इह न इत्युक्तत्वात् इति पूर्वमुक्तमेव। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। न चात्र समुच्चयन्यतरस्याम् इत्यत्र क्रियासमविहारे इत्यस्य अननुवृत्तेरुक्तत्वात् कथमिह पौनः पुण्यावगतिरिति वाच्यम्। आचसत्यलोकात् आचाबीचेः, लोकादाचाबीचेः परिवर्तमानम् इति समव्याहारेण तदुपपत्तेः। उदाहृतश्रुतौ तु पौनः पुण्यम् असकृतपदगम्यम् इत्यदोषः। कल्पतरुग्रन्थे तु जायस्व अम्रियस्वेत्यत्र क्रियासमविहार इति सूत्रेण लोड् इत्युक्तं, तत्तु द्वित्वापत्तेरुपेक्ष्यम् इति शब्देन्दुशेखरे प्रपञ्चितम् इति उदग्रन्थस्थाः केचन विचाराः प्रकृते व्याख्यात्रा उपस्थापिताः। ते यथामति अस्माभिः पठिताः अवगन्तुं च यत्तं प्रकरणमिदं सम्पन्नतां गतम्। 11 अन्तिमः च पाठः सम्पन्नतां गतम् अभूत्। मित्राणि, उत्तरार्धे लकारार्थप्रकरणं परिसम्पन्नम्। अधुना वयम् उत्तरार्धे अग्रिमं प्रकरणं पठामः। तत्र महदिदम् अग्रिमं प्रकरणं भवति कृदन्तप्रकरणम्। तत्र कृदन्तप्रकरणं विशालं भवति। कृदधिकारः अस्माभिः ज्ञायते, पठितः अस्ति पूर्वं। शब्दाधिकारे क्वचित् एकाचोपशोपश इत्यादि सूत्रपठनवेलायां वा इति स्मरामि। तत्र क्वचित् अस्माभिः कृदधिकारः पठितः आसीत्। नाम कुत आरभ्य क्व यावत् अयं कृदधिकारः वर्तते इति पठितम्। कृदधिकारे वयं सर्वादौ कृताम् एव भेदविशेषं कृत्यप्रकरणं पठिष्यामः। कृत्यानां चर्चा अस्माकम् असकृत् पूर्वं प्रवृत्ता वर्तते, वयं जानीमः। कृत्यानां कर्तरि वा इति वा भवतु, अथवा सद्यः एव लकारार्थप्रकरणे अपि कृत्यानां विधानं तत्र अस्माभिः पठितं। ते कृत्याः विशेषेण इदानीं पठिष्यन्ते। तदनन्तरम् अस्माभिः पूर्वकृदन्तप्रकरणं पठिष्यते। ततः मध्ये उणादयः पठिष्यन्ते। ततः अस्माभिः उत्तरकृदन्तप्रकरणं पठिष्यते। तदुत्तरं वयं वैदिकप्रक्रियां स्वरप्रकरणादिकं च सर्वं पठिष्यामः। अतः उत्तरार्धे एतावता उत्तरार्धस्य एतावता अस्माभिः अर्धभागः प्रायः समाप्तिं नीतः। एतावता तिङन्तं पठित्वा इति अहम् अनुमिनोमि। इतरथा गच्छता कालेन अस्माभिः तत्र ज्ञास्यते एव। तत्र ग्रन्थकारः मूले कथयति, उत्तरार्धे कृदन्ते कृत्यप्रकरणम् इति। अथ कृदन्तप्रकरणम् इति वक्तव्यं। ततः अथ कृदन्तप्रकरणे कृत्यप्रकरणम् इति च वक्तव्यम्। एवं खलु। तत्र अस्माभिः कृदतिङ् इत्यत्र पूर्वं पठितम्। अस्मिन् धातोः अधिकारे तिङ्भिन्नाः प्रत्ययाः
कृतसंज्ञकाः भवन्ति इति। समीचीनम्। तत्र वेरप्रुक्तस्य इति सूत्रात् पठनात् पूर्वमिदं सूत्रं शब्दाधिकारे पठितमासीत् इति अहं स्मरामि। भवतु। तत्र कृदतिङ् इति सूत्रार्थः पूर्णतां न याति यदि तत्र सम्बध्यते यः अधिकारः सः अधिकारः अस्माभिः न पठितः स्यात्। तस्य अधिकारस्य पूर्वं सामान्यतया अस्माभिः चर्चा विहिता। विशेषेण तु अधुना सः अधिकारः अथवा तदधिकारसूत्रं पठ्यमानं वर्तते। एवञ्च एतेन अधिकारसूत्रेण च अस्य कृदन्ते कृत्यप्रकरणस्य प्रथमः पाठः आरब्धो भवति। शब्दान्तरैः कथयामि चेत् कृतप्रकरणे अवान्तरप्रकरणमिदं भवति कृत्यप्रकरणं। यथा तिङन्तेषु अवान्तरप्रकरणानि अस्माभिः बहूनि पठितानि, तद्वत् इदं कृदन्ते अवान्तरप्रकरणं, कृदन्तेषु अवान्तरप्रकरणं कृत्यप्रकरणं वर्तते। कृत्यानाम् अपि कृतसंज्ञैव भवति। तद् अग्रे उत्तरोत्तरं सर्वम् अस्माभिः स्फुटीकरिष्यते। समीचीनं। व्याख्याता कथयति, अथ कृदन्तप्रक्रिया निरूप्यते। तदेवं प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवं खलु। इति प्रतिज्ञातेषु तृतीयाध्यायस्थप्रत्ययेषु प्रथमपादे प्रत्ययः परश्च इत्यारभ्य कुषिरञ्जोः प्राजांशन् परस्मैपदं च इत्यन्तैः सूत्रैः विहिताः कतिचित् प्रत्ययाः निरूपिताः। नाम एतावता अस्माभिः तृतीया पूर्वमुक्तं खलु प्रत्ययाः निरूप्यन्ते तृतीयाध्यायगोचराः। प्रत्ययः परश्च इत्यतः आरभ्य कुषिरञ्जोः प्राजांशन् परस्मैपदं च। एवं खलु। तत्र कर्मकर्तृप्रकरणस्य एव अन्तिमं सूत्रमिदं पठितं खलु। किं कुषिरञ्जोः प्राचां परस्मैपदं च। अतः कतिचित् प्रत्ययः निरूपितः। अथ तदुत्तरसूत्रविहितान् निरूपयितुम् उपक्रमते। नाम कुषिरञ्जोः प्राचांशन् परस्मैपदं च इति सूत्रानन्तरं तत्र साक्षात् अग्रिममेव सूत्रम् अत्र पठ्यमानं वर्तते। अधुना व्याख्याता कथयति, सूत्रविहितान् कान् नाम तदुत्तरसूत्रविहिताः के नाम प्रत्ययाः। तान् प्रत्ययान् निरूपयितुम् उपक्रमते। ते प्रत्ययाः अत्र कृतप्रत्ययाः पठनीयाः वर्तन्ते। धातोः इत्यस्य सूत्रं तृतीयाध्यायः अस्ति, प्रथमः पाठः अस्ति। 91तमं च इदं सूत्रं भवति। सूत्रे एकमेव पदं भवति। धातु इति मूलशब्दस्य पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। एवं खलु। तत्र कथयति मूले, आतृतीया समाप्तेरधिकारोऽयं। व्याख्याता च कथयति आतृतीये इति। अग्रे कथयति आतृतीयाध्यायपरिसमाप्तेरित्यर्थः। नाम अत्र वयं प्रथमे पादे स्मः। अस्मात् प्रथमात् पादादारभ्य तत्र तृतीयाध्यायस्य समाप्तिं यावत्, नाम अस्मिन् प्रथमे पादे अपि 91तमा सूत्रादारभ्य तृतीयाध्यायस्य समाप्तिं यावत् ये प्रत्ययाः वक्ष्यन्ते ते प्रत्ययाः धातोः भवन्ति इत्यर्थः।
अतः धातोः इति अयम् अधिकारः वर्तते। इतः पूर्वमपि केचन प्रत्ययाः अस्माभिः धातोः अधिकारे पठिताः, तद्धातुग्रहणं तत्र तत्तत् सूत्रेषु अस्माभिः दृष्टमेव। तत्र धातोरेकाचो हलादेः क्रियासंविहारे यङ् इत्यादिषु तत्र तत्र विशेषेण धातोः ये प्रत्ययाः विहिताः ते प्रत्ययाः उक्ताः दृष्टाः एव। समीचीनम्। इदानीम् अग्रे उपपदसमासप्रकरणे पठितम् उपपदं प्रकृतेपि अपेक्षितम् इति कृत्वा तत्र पठितं सूत्रं स्मारयति। अस्तु, परन्तु ततः पूर्वं व्याख्याता कथयन् अस्ति, एतच्च भाष्ये स्पष्टं आतृतीयाध्यायपरिसमाप्तेः अयम् अधिकारो भवति इति एषोऽधिकारः भाष्ये स्पष्टः अस्ति इति भावः। सम्यक्। अस्तु, अग्रे तत्रोपपदं सप्तमीस्थम् इति अस्माभिः पूर्वम् इदं सूत्रं सुष्ठुतया पठितमस्ति कुम्भं करोति इति कुम्भकारः इत्यादीनां रूपाणां साधनवेलायां। तत्र भवन्तः स्मरेयुः अस्य सूत्रस्य अर्थं। सप्तम्यन्ते पदे कर्मणि इत्यादौ वाच्यत्वेन स्थितं कुम्भः इति तद्वाचकं पदम् उपपदशून्यं स्यात् तस्मिंश्च सत्येव वक्ष्यमाणः प्रत्ययः। अथवा एतस्मिन् धात्वधिकारे तृतीये यद् सप्तमी निर्दिष्टं तद् उपपदशून्यं भवति इति इतोपि सरलतमरीत्या काशिकाग्रन्थे तत्रोपपदं सप्तमीस्थम् इत्यस्य अर्थः वर्तते। किञ्च अस्माभिः विस्तरेण पूर्वम् अस्य अर्थः पठितः अपि अस्ति कुम्भकारः इत्यादिरूपाणां निर्माणसमये इति भावः। समीचीनम्। ततः पूर्वं तत्रैव नैव तद् वेरपृक्तस्य इत्यतः पूर्वं पठितं सूत्रं स्मारयति। कृदतिङ् व्याख्याता कथयति कृदतिङ् इति व्याख्याता आहत्य कथयन् अस्ति तत्रोपपदं सप्तमीस्थम् इति कृदतिङ् इति व्याख्यातं प्राक् अनयोः द्वयोः व्याख्या पूर्वं कृता वर्तते इति भावः। अस्मिन् धातोः अधिकारे तिङ्भिन्नाः प्रत्ययाः कृशून्यकाः भवन्ति इति सूत्रस्य अर्थः भवति। तत्र सार्थम् इदं सूत्रम् अस्माभिः पूर्वं ज्ञातं वर्तते। ततः इदानीं मित्राणि काचित् विशिष्टा परिभाषा अस्माभिः कृतप्रत्ययानां सन्दर्भे पठनीया वर्तते, यस्याः अग्रे सर्वत्र अपेक्षा भविष्यति। तदर्थं तत्र सूत्रम् अग्रिमम् अस्ति, परिभाषासूत्रमेव अस्ति। वासरूपो स्त्रियाम् इत्यस्ति। अत्र वा इति प्रथमं पदं भवति अव्ययपरम्, अव्ययात्मकम्। असरूपः इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं पदं भवति। अस्त्रियाम्, अस्त्रियाम् इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। तत्र व्याख्याता कथयति असरूप इति छेदः, स च अस्माभिः कृत एव परिभाषेयम्। कथयति अधिकारत्वे स्वरितत्वकल्पना गौरवादिति भावः इति। एवं खलु, नाम अधिकारः अस्य
न गृह्यते। परिभाषात्व नाम परिभाषासूत्रमिदं वर्तते। अनियमे नियमकारिणी परिभाषा भवति इति वयं जानीमः। व्याख्यात्रा अधिकारत्वं न स्वीकृतं विशेषेण परिभाषेयम् इति कुतः उक्तं तद्विषये किञ्चित् कथयन् अस्ति। किम् अधिकारत्वे स्वरितत्वकल्पना गौरवादिति भावः। नाम अधिकारत्वम् अस्य यदि स्वीक्रियेत तर्हि प्रकृते अस्य स्वरितत्वं कल्पनीयं भवेत्, तच्च गौरवाय इति भावः। अतः परिभाषा स्वीक्रियताम्। तत्र यथाकालं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषं वा आदाय यथा अपेक्षा अस्ति तथा अस्याः परिभाषायाः उपयोगः क्रियताम्। परिभाषात्वं कथम् इति इतोपि एतद् विषये विस्तरेण पठित्वा अस्माकं स्पष्टता भविष्यति। एवं खलु। अग्रे कथयति असरूप इति लिङ्गनिर्देशः। नाम तत्र प्रकृते विग्रहम् आदौ यदि कुर्मः समानं रूपं यस्य सः स्वरूपः, न स्वरूपः असरूपः। बहुव्रीहि गर्भ नञ् तत्पुरुषसमासः प्रकृते वर्तते। लिङ्गनिर्देशः नाम असरूपः इति लिङ्गनिर्देशः कः अथवा किं तात्पर्यं लिङ्गनिर्देशः इत्यनेन इति चेत् प्रकृते पुल्लिङ्गः ज्ञायमानः वर्तते असरूपः इति श्रवणेन। एवञ्च धातोः अधिकारे अग्रे यः असरूपः वर्तते कः सः प्रत्ययः। प्रत्ययः पुल्लिङ्गे खलु व्यवह्रियते अस्माभिः। एवं खलु। तदेव कथयति व्याख्याता अग्रे यत्र असरूपप्रत्ययः विधास्यते तत्र वा इत्युपतिष्ठते। एवं खलु। यत्र असरूपप्रत्ययः नाम कदाचित् प्रत्ययानां स्वरूपे साम्यं भवति, कदाचित् प्रत्ययानां स्वरूपे समानता न भवति, रूपे समानता न भवति। एवं खलु। तर्हि प्रकृते उच्यमानम् अस्ति यत्र असरूपप्रत्ययः विधास्यते नाम पूर्वप्रत्ययापेक्षया अथवा कस्यचिद् एकस्य प्रत्ययस्य अपेक्षया अन्यस्य कस्यचित् प्रत्ययस्य रूपभेदः यदि भविष्यति तर्हि तत्र वा इति उपतिष्ठते, वा इति आगत्य उपस्थितः भवति इति भावः। एवं खलु। अग्रे कथयति व्याख्याता वेत्यतः प्राक् बाधक इति शेषः। वे इत्यतः पूर्वं बाधकः इति तत्र अवगन्तव्यम्। एवं खलु। असरूपः वा बाधकः भवति इति यावत् असरूपः यः वर्तते प्रत्ययः सः वा अर्थात् विकल्पेन बाधकः भवति। एवं खलु। इदानीं पृथक् पृथक् प्रत्ययद्वयं यदि क्वचित् लब्धं तर्हि नाम एकेन सूत्रेण केनचन विहितः प्रत्ययः अपरेण च सूत्रेण केनचन विहितः प्रत्ययः तर्हि कदाचित् तेषु बाध्यबाधकभावः अपि भवति। कस्मिंश्चित् अर्थे कश्चन प्रत्ययः विहितः तत्रैव अन्यः प्रत्ययः आरब्धः तर्हि सः आरभ्यमाणः विधिः बाधकः अपवादभूतः भवति। प्रकृते किम् उच्यमानं वर्तते असरूपः यः प्रत्ययः सः वा बाधकः नाम विकल्पेन बाधकः भवति। नाम एकस्मिन् पक्षे प्रबाध्य उपतिष्ठते अपरस्मिन् पक्षे प्रबाध्य नोपतिष्ठते इत्युच्यते। एवं खलु। इति अयं कश्चन विशेषः अत्र उक्तः। अग्रे कथयति
कस्य बाधकः वा इत्यकाङ्क्षायाम् उत्सर्गस्य इत्यर्थः लभ्यते। एवं खलु, कस्य बाधकः इति चेत् उत्सर्गस्य वा न वा। यतः सामान्यतया क्वचित् अपवादाः न क्वचित् उत्सर्गाः अपि अपवादान् बाधन्ते, तद्विषये अपि अस्माभिः पूर्वं पठितं। परन्तु सामान्यतया सार्वत्रिकः नियमः तु अयमेव यत् उत्सर्गशास्त्रं प्रबाध्य अपवादशास्त्रं प्रवर्तते इति भावः। अतः प्रकृते अपवादशास्त्रं विकल्पेन अर्थात् वा उत्सर्गशास्त्रस्य बाधकं भवति इति अर्थः ज्ञेयः। व्याख्याता कथयति फलितमाह, अत्र यः अर्थः लभ्यते तमर्थं कथयति इति भावः। किमाह, अस्मिन् धात्वधिकारे असरूपः अपवादप्रत्ययः, अयमर्थः कुतः लब्धः? धातोः इति लब्धं, प्रत्ययः परश्च इति च अस्ति, तदपि आयातं। वा असरूपः स्त्रियां, तर्हि उत्सर्गापवादव्यवस्था तु अस्ति एव, आरम्भादेव वयं जानीमः। परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः, एवं रीत्या तत्र बाध्यत्वं भवति। परत्वात् वा एवं खलु, नित्यत्वात् वा अन्तरङ्गत्वात् वा अपवादत्वात् वा बाध्यत्वं भवति। परन्तु प्रकृते तु असरूपः अपवादप्रत्ययः उत्सर्गस्य विकल्पेन बाधकः भवति, बाधकः वा स्यात्। एवं खलु। अपि च किम् उक्तम्? अस्त्रियां, सूत्रे उक्तं खलु, न स्त्री अस्त्री तस्याम् अस्त्रियाम्। एवं खलु। तत्र अस्त्रियाम् इत्यस्य अधिकारं अर्थं कथयति स्त्र्यधिकारोक्तं विना। एवं खलु, स्त्र्यधिकारोक्तं विना इति। इदानीं प्रकृते कृदन्तेष्वपि स्त्रियां तिन् इत्यादिषु स्त्रियाम् इत्येतस्य अधिकारः अन्तर्भवति। तत्र व्याख्याता कथयन्नेव अस्ति, स्त्रियां तिन् इति वक्ष्यमाण स्त्र्यधिकारस्थम् अपवादं विना इति। ततः पूर्वमुक्तवान् खलु, स्त्र्यधिकारोक्तं विनाति, विना इति विनेति इति वक्तव्यं, विनोति इति जातमस्ति, तद् किञ्चित् भवन्तः परिष्कुर्वन्तु मूले। ततः कथयति स्त्र्यधिकारस्थस्तु असरूपः प्रत्ययः उत्सर्गस्य नित्यमेव बाधकः इति भावः। एवं खलु, नाम असरूपः प्रत्ययः उत्सर्गस्य विकल्पेन बाधकः भवति, नाम पक्षे प्रवर्तते पक्षे न प्रवर्तते इत्युच्यते। स्त्र्यधिकारे तथा नास्ति। यतः अस्माभिः इदं स्मर्तव्यं, कृदन्तेषु अपि स्त्र्यधिकारः वर्तते, स्त्रियां तिन् इत्यतः सः आरब्धः भवति, तस्य परिधिः इत्यादिकं सर्वम् अग्रे अस्माभिः ज्ञास्यते। एवं खलु। तर्हि इदानीम् उदाहृत्य प्रदर्शयति, उदाहरणं प्रस्तौति। नाम अस्मिन् धात्वधिकारे असरूपप्रत्ययः विकल्पेन उत्सर्गस्य बाधकः भवति इति यदुक्तं तद्विषये कथयति। तत्र कथयति अणुल्तृचौ इत्युत्सर्गः। उत्सर्गतः धातोः णुल् अपि च तृच् इति प्रत्ययः विहितः भवति। उत्सर्गः नाम सामान्यतया विहितः भवति, सर्वेभ्यः धातुभ्यः णुल् इति अपि च तृच् इति विहितः। अग्रे कथयति युगपधज्ञा प्रीग्रहकः इत्यपवादः, अयं त्वपवादः अस्ति। एवं खलु। कथं, कुतः इति चेत् युगपधाः सन्ति यधातवः, ज्ञाधातुः, प्रीधातुः, कृ इति च धातुः यः वर्तते, तेभ्यः विशेषविहितत्वात् कप्रत्ययः भवति। एवं खलु। अतः अयम् अपवादः वर्तते उत्सर्गस्य णुल्तृचौ इत्येतस्य। एवं खलु। तत् कथयति तद्विषये णुल्तृचावपि भवतः
इगुपतज्ञाव्रीग्रहकः इत्यनेन कः प्रत्ययः विधेयः यदि तर्हि णुलृतृचावपि भवतः यत् अपवादः वा विकल्पेन बाधको भवति इति खलु उच्यते। अतः तत्र उदाह्रियते विक्षिपः इति। विक्षिपः इति कप्रत्ययपक्षे अस्ति। विउपसर्गपूर्वकक्षिपधातोः इगुपतज्ञाव्रीग्रहकः इति पठिष्यते सूत्रमस्माभिः। तेन सूत्रेण कप्रत्ययः विधीयते। कप्रत्ययस्य अस्य ककारस्य इदसंज्ञा भवति। तत्र अकार एव अवशिष्यते। अतः तत्र विक्षिप विक्षिप एवं खलु। ततः सस्यऋत्विसर्गे सति नाम विभक्तिकार्ये कृते सति विक्षिपः विक्षिपः विक्षिपौ विक्षिपाः इत्यादयः अत्र प्रयोगः अथवा इत्यादीनि रूपाणि अत्र भवन्ति। सम्यक्। ततः पक्षे णुल् भवति त्रिजपि भवति। णुल् यदि णुल्तृचौ इत्यनेन णुल् कृतः यदि तर्हि विक्षेपकः इति भवति। लघुपदगुणः तु भवति। कप्रत्यये परतः लघुपदगुणः न भवति तस्य कित्वात् ङीति च इति गुणनिषेधस्य उपस्थित्या इति भावः। विक्षेपकः इति णुलः पक्षे त्रिचः पक्षे विक्षेप्ता अत्रापि गुणः तु भवति लघुपदगुणः। एवं खलु। अत्र वयं पश्यामश्चेत् तर्हि अपवादप्रत्ययः यः वर्तते कप्रत्ययः सः उत्सर्गस्य अपेक्षया असरूपत्वं भजते। उत्सर्गभूतौ णुल् अपि च त्रिच् इत्येतौ णुलः वु अवशिष्यते त्रिचः तृ अवशिष्यते। आभ्यां सह समानता नाम रूपे समानता कप्रत्ययस्य नास्ति। कप्रत्यये तु अकारः अवशिष्यते अ इति अवशिष्यते। अतः समानता नास्ति। एवं खलु। ततः कथयति असरूप इति किम्? असरूपः इति कुतोच्यते? कथयति कर्मण्यण् एवं खलु। कर्मण्युपपदे धातोः अण् स्यात् इत्युच्यते खलु। कथयति इत्युत्सर्गः नाम कर्मण्यण् इति उत्सर्गः वर्तते। आतोनुपसर्गे कः इति अपवादः वर्तते। एवं खलु। कर्मण्यण् इति सूत्रम् अस्माभिः समासेषु पठितं। कुम्भकारः इत्यस्य रूपसाधनाय तत्र पठितं। कुम्भकारः इत्यस्य रूपसाधनवेलायाम् इदं यस्य सूत्रस्य परिचयः अस्माकम् अस्ति। आतोनुपसर्गे कः इति तु पठिष्यते। नाम आकारान्तः यः धातुः तस्मात् कप्रत्ययः भवति अनुपसर्गे उपपदे। नाम उपसर्गभूतम् उपपदं न भवेत्। उपसर्गः ततः पूर्वं न भवेत् इति भावः। तर्हि प्रकृते उत्सर्गतः कर्मण्यण् इति विधीयते। अपवादतः आतोनुपसर्गे कः इति कप्रत्ययः विधीयते। रूपम् अत्र उच्यते गोदः कम्बलदः। गां ददाति इति गोदः, कम्बलं ददाति इति कम्बलदः खलु। अतः प्रकृते तत्र गां ददाति इति गोदः इत्येतस्मिन् विषये गोदः इत्यत्र गां ददाति इति गोदः इति खलु। तर्हि गाम् इति उपपदे सति दा इति आकारान्तात् धातोः आतोनुपसर्गे कः इत्यनेन सूत्रेण कप्रत्ययः भवति। आतोलोपिटि च इत्यनेन आकारस्य च लोपे सति गोद् आ गोदा इति रूपं सिद्धं भवति। किम् उक्तं गतपङ्क्तौ स तु सरूपत्वान् नित्यं बाधक एव वा न वा। यतः कर्मण्यण् इत्यनेन यः अण् विधीयते तस्य किम् अवशिष्यते? अ अवशिष्यते। आतोनुपसर्गे कः इत्यनेन यः कप्रत्ययः विधीयते तस्यापि किम् अवशिष्यते? अ इत्येव अवशिष्यते। ककारः यः तत्र वर्तते तस्य ककारस्य तु इतसंज्ञा भवति। एवं खलु। अतः प्रकृते तत्र
गोदकम्बल कम्बलद इत्यत्र कम्बलं ददाति कम्बलदः इदानीम् अत्र कर्मणि उपपदं वर्तते नाम कर्म उपपदं वर्तते इति कृत्वा कर्मण्यण् इत्यनेन अण् अपि स्यात् यदि असरूपात् असरूपः इति नोच्येत नाम स्वरूपः यः वर्तते सः अपि अपवादः विकल्पेन बाधकः भवति स्म नाम अणः कप् प्रत्ययः विकल्पेन बाधकः अत्र भवति स्म इति भावः एवं खलु अणि तु सति परतः णित्वात् वृद्धिः स्यात् नाम अण् किमर्थं नाम अणि सति किं गोदः इति प्रयोगः साधयितुं शक्यते वा इति चेत् अण् यदि विहितः तर्हि वृद्धिः न स्यात् परन्तु निमित्ताभावात् आतोलोपीटि च इत्यनेन आकारस्य प्रकृते लोपः न स्यात् एवं किल तदा वयम् आतोलोपि इति च इत्येतस्य यदि सूत्रार्थं पश्यामः तर्हि विषयः स्पष्टः भवति किमुच्यते अजाद्योः आर्धधातुकयोः ङिदिटोः पश्यन्तु ङितिडोः परयोः आतः लोपः स्यात् कितपरकत्वम् अपेक्षितम् ङित् इट् वा परतः भवेत् इति उक्तं परन्तु प्रकृते तु कितपरकत्वं न लभ्येत अणि सति तेन दा इत्यत्र दकारात् परतः विद्यमानस्य अकारस्य लोपः न स्यात् गोदः कम्बलदः इति अपेक्षितानि इष्टानि रूपाणि न लभ्येरन् अतः प्रकृते कप्रत्ययः एव अपेक्षितः अणि तु सति अनिष्टानि रूपाणि लभ्येरन् वा न वा इति अस्ति तत्र अण् यदि कृतः चेदपि तत्र आम् सवर्णदीर्घे सति पुनरपि गोदा इत्येव स्यात् गोदा पर्जन्यवल्लक्षणप्रवृत्त्या वृद्धिरपि स्यात् गोदा गोदाः कम्बलदाः इति आकारान्तत्वमेव अनिष्टं सम्पद्येत इति भावः अतः कप्रत्ययः अत्र अपेक्षितः एवं खलु अग्रे व्याख्याता अत्र कथयति नानुबन्धकृतमसारूप्यं न अनुबन्धकृतम् असारूप्यं नाम असारूप्यम् अनुबन्धकृतं न भवति यदि भवन्तः अथवा पूर्वपक्षी अत्र इदं कथयेत् अण् का अनयोः भेदः अस्ति खलु अणिणकारः श्रूयते क इत्येतस्मिन् ककारः श्रूयते अतः भेदः अस्ति इति चेत् अनुबन्धकृतम् असारूप्यं न भवति भोः एवं खलु तत्र अनुबन्धरहितस्य एव असारूप्यं भवति एवं खलु अतः प्रकृते तु तदेव कथनस्य व्याख्याताग्रे इति वचनात् अनुबन्धो न सारूप्य प्रतिबन्धकः सारूप्यस्य प्रतिबन्धकः अनुबन्धः न भवति अनुबन्धविनिर्मुक्तस्य एव अवशिष्टस्य शब्दस्वरूपस्य अथवा प्रत्ययस्वरूपस्य निर्णयः क्रियते आम् सरूपता अस्ति वा विरूपता अस्ति असरूपता वा अस्ति इति भावः एवं किल इति एवम् अग्रेपि सर्वत्र अस्माभिः ज्ञातव्यं क्वचित् विशिष्टा व्यवस्था यदि स्यात् अस्य नियमस्य शैथिल्ये तर्हि तत्रैव अस्माभिः अवलोकयिष्यते अन्यथा तत्र प्रकृते एव अस्माभिः स्पष्टता ज्ञातव्या एवमेव अग्रेपि अनुसरणम् अस्माभिः कर्तव्यं वासरूपविधिम् आदाय रूपाणां सिद्ध्यर्थं सम्यक् इदानीं वासरूपः अस्त्रियाम् इत्यत्र अस्त्रियां यदुक्तं तद्विषये अपि अत्रैव उदाह्रियमाणं वर्तते व्याख्यात्रा किं कथयति अस्त्रियां किं स्त्रियां तिन् इत्युत्सर्गः अयम् उत्सर्गः वर्तते स्त्रियां तिन् इति अग्रे कथयति अप्रत्ययात् इति प्रत्ययान्तात् विहितः अकारप्रत्ययः तस्य अपवादः कस्य क्तिनः अपवादः
सः बाधकः एव भवति। किमुदाहरणं? चिकीर्षा। चिकीर्ष इति प्रत्ययान्तशब्दः वर्तते। कः प्रत्ययः तत्र? सन् प्रत्ययः। धातोः कर्मणः समानकर्तृकादिच्छायां वा एवं खलु। अतः इदानीम् अस्मात् सन्नन्तात् स्त्रीत्वविवक्षायां प्रत्ययः यः विधेयः सः अ इति भवति। अप्रत्ययात् इत्यनेन विधीयते। तदग्रे पठिष्यते। चिकीर्ष अचिकीर्षा पुनः अदन्तलक्षणं तापम् आश्रित्य चिकीर्षा इति रूपं भवति। तत्सर्वम् अग्रे वयं विस्तरेण पठिष्यामः। अत्र यदि चिकीर्ष इति प्रत्ययान्तात् क्तिन् स्यात् तत्र चिकीर्षति अकारस्य लोपः चिकीर्षति ष्टत्वे च सति चिकीर्ष्टिः इति अनिष्टं किमपि रूपं स्यात्। एवं खलु। तत्तु नापेक्षितम्। अतः प्रकृते क्तिनः तत्र असरूपः यः प्रत्ययः अह इति अस्ति, अप्रत्ययात् इत्यनेन यः विधीयते, सः तु क्तिनः बाधकः भवत्येव। विकल्पेन बाधकः इति तत्र न भवत्येव इति भावः। अतः चिकीर्षा इत्येव भवति। नाम वासरूपः अस्त्रियाम् इति, अस्त्रियाम् इति पदग्रहणेन एषः वासरूपविधिः, वासरूपविधिरित्युच्यते। स्त्र्यधिकारे नाम कृदन्तोक्ते स्त्र्यधिकारेण भवति। स्त्रियाङ्क्तिनेति स्त्रियाम् इति अधिकारेण भवति भावः। अग्रे कथयति। व्याक्रोशी व्याकृष्टिः इत्यत्र तु कर्मव्यतिहारेण च स्त्रियाम् इति न च क्तिनो बाधकः वा भवत्येव। अत्र तु क्तिनः बाधकः न च विकल्पेन भवति। कुतः कथयति? अस्त्रियाम् इति निषेधस्तु नास्ति। नाम सः निषेधः अत्र न प्रवर्तते। कुतः? तस्य णचः स्त्रियाम् इति अधिकारोक्तत्वाभावात् इति। तस्य णचः, कस्य णचः? यः णच् प्रकृते कर्मव्यतिहारे णच स्त्रियाम् इत्यनेन विहितः। इदानीम् अस्याः पङ्क्तेः पूर्णतया अर्थः यदि अवगन्तव्यः तर्हि व्याक्रोशि इत्यस्य सूत्रस्य सिद्धिः, व्याकृष्टिः इत्येतस्य च, क्षन्तव्य, व्याक्रोशि इति रूपस्य सिद्धिः, व्याकृष्टिः इत्येतस्यापि रूपस्य सिद्धिः अत्र द्रष्टव्या। वि आङ् इति उपपदपूर्वकतया कृशधातोः तत्र णच् प्रत्ययः भवति। केन? कर्मव्यतिहारेण च स्त्रियाम्। एवं खलु। का स्थितिः जायते? व्याकृश अ, णचः किमवशिष्यते? अ। लघुपदगुणः व्याक्रोश अ, व्याक्रोश इति। व्याक्रोश इत्यवस्थायां वयम् अग्रे उत्तरकृदन्तप्रकरणे एकं सूत्रं पठिष्यामः। णच स्त्रियामै, नाम अत्र णजन्तात् स्त्रियाम् ऐ इति प्रत्ययः भवति। तद्धिसंज्ञकः सः व्याकृश आ, यस्य च इत्यनेन पूर्व अकारस्य लोपः भवति। व्याकृश इति आयाति। इदानीम् अयन्तता अस्य वर्तते। अयन्तता वर्तते इति कृत्वा टिड्ढाणैन्दोयसज् इत्यनेन ङि प्रत्ययः भवति। व्याक्रोशी विभक्तित्वात् सुप्रत्ययः अन्यायनसोर्लोपे सति व्याक्रोशी इति रूपं तत्र सिद्धं भवति। व्याकृष्टिः इति तु क्तिनः पक्षे वर्तते। व्याकृशति षत्वं ष्टुत्वम् इत्यादिकं कृत्वा व्याकृष्टिः इति रूपं सिद्धं भवति। तत्र किं कथयति व्याख्यातः पश्यन्तु। इत्यत्र कथयति व्याक्रोशी व्याकृष्टिः इत्यत्र तु कर्मव्यतिहारेण च स्त्रियां, कर्मव्यतिहारेण च स्त्रियाम् इति सूत्रम् अष्टाध्याय्यां क्व अस्ति इति चेत् तृतीयाध्यायस्य तृतीयपादस्य 43 इदं सूत्रं भवति। सम्यक् कथयति इति णच् क्तिनो बाधकः भवत्येव। इदानीं क्तिन् क्व अस्ति? क्तिन् इति चेत् तस्मिन्नेव पादस्य, तस्मिन्नेव अध्यायस्य, तस्य एव अध्यायस्य तृतीयपादस्य 94तमं सूत्रं भवति। तर्हि अयमधिकारः तु अग्रे अस्ति। णच् सूत्रं तु णच् विधायकं सूत्रं तु पूर्वमस्ति। अतः अत्र अयं विशेषः न प्रवर्तते। नाम
नाम वासरूपविधेः निषेधः अत्र न प्रवर्तते। वासरूपविधिरत्र भवत्येव। नाम एकः अत्र स्त्र्यधिकारस्थः वर्तते, अपरः ततः बहिर्भूतः वर्तते। तयोः द्वयोः यदि प्राप्तिः वर्तते तर्हि तत्र विकल्पेन बाधकः भवत्येव। तर्हि प्रकृते क्तिनः विकल्पेन बाधकः णच् इति भवत्येव विशेषेण विहितत्वात् इति भावः। सम्यक्। ततः तदेव उक्तवान् खलु अस्त्रियाम् इति निषेधस्तु नास्ति। तस्य णिचः स्त्रियाम् इत्यधिकारोक्तत्वाभावात्। अतः स्त्रियाम् इत्यधिकारे अपि अस्माभिः जागरूकतया भाव्यं। नाम बाध्यबाधकभावः ययोः जायमानः वर्तते तयोः उभयोः अपि सत्ता स्त्रियाम् इति अधिकारे नाम तत्र कृदधिकारे स्यात्। नाम वासरूपविधेः निषेधः यदि स्त्रियाम् इति अधिकारे वक्तव्यः वर्तते तर्हि उत्सर्गापवादौ उभावपि स्त्रियाम् इत्यधिकारे एव अपेक्षितौ भविष्यतः। एवं न एकं तु अस्ति स्त्र्यधिकारस्थं, यथा क्तिन् इति अस्ति। क्तिन् प्रत्ययः यः स्त्र्यधिकारस्थः वर्तते, परन्तु णच् इति स्त्र्यधिकारबहिर्भूतः वर्तते। अतः तत्र वासरूपविधेः निषेधः न भविष्यति। वासरूपविधिना तत्र अपवादः उत्सर्गस्य विकल्पेन बाधकः भविष्यत्येव इति भावः इति अस्याः पङ्क्तेः अयमाशयः। तर्हि इतः परम् अग्रे सर्वत्र इदम् अवधेयम्। स्त्र्यधिकारं विहाय अन्यः यः असरूपः विधिः सः वा अर्थात् विकल्पेन उत्सर्गस्य बाधकः भवति, स्वरूपस्तु नित्यं बाधकः भवति इति भावः। सम्यक्। इति कश्चन विशेषः अस्माभिः अस्याः परिभाषायाः प्रकृते दृष्टः। अधुना अग्रे वयं पश्यामः। एतावता धातोः इति अधिकारः वासरूपविधिर्वा सः नाम एते विषयाः नाम अग्रे सर्वस्मिन्नपि कृतसंज्ञके प्रकरणे प्रवृत्ताः भविष्यन्ति। निषेधान् अपवादांश्च विहाय वासरूपविधेः क्वचित् कश्चन अपवादः यदि स्यात् अग्रे केनचन ज्ञापकेन लिङ्गेन वा तत्सर्वं वयम् उत्तरोत्तरम् अग्रे पठिष्यामः इति भावः। ततः इदानीं यथा पूर्वमुक्तं वयं कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। कृत्याः इति अधिकारविषये अधुना उच्यमानं वर्तते। तत्र सूत्रं कृत्याः इत्येव अस्ति। प्रथमाविभक्तेः बहुवचनान्तमिदं भवति। कथयति अग्रे ग्रन्थकारः अधिकारोऽयं मूलः प्राक् ऊल् इत्येतस्मात् पूर्वम् अयम् अधिकारः वर्तते इति भावः। एवञ्च ऊल् इति क्व भवति एवं खलु इति चेत् तत्र वयं सूत्राणि इतः आरभ्य यदि पठामः तव्यतव्यानीयरः चोयते पौरोदुदात् शकिसहोश्च कदमदचरिमर्चानुपसर्गे अवध्यपण्यवर्याकर्षे पणिलव्यानिरोधेषु वह्यङ्करणम् अर्यस्वामि वैश्ययोः उपसर्याकाल्या प्रजने अजर्यं सङ्गतं वदस्व विज्ञप्च भुवो भावे हनस्त च एतिस्तुषा स्विरुषः किपु ऋतुपदः च कृपिचितेः ईचघनः भ्रियो संज्ञायां मृजैर्विभाषा राजसूयसूर्यमृषोद्यरुच्य कुप्य कृष्टपच्या विथ्याः विद्यौ नद्यौ नदे पुष्यद्यौ नक्षत्रे विभूय विनीयजित्यामुञ्जकल्कहरिषु प्रत्यभिभ्यां ग्रहेश्छन्दसि वदास्वैरिवाह्या पक्षेषु च भाषाकुरुषोः योग्यञ्च पत्रे अमावस्यदन्यतरस्याम् छन्दसि निष्टर्किते बहुय प्रणयोन्नियोच्छिष्यमर्यस्तर्याधर्यखन्यखान्य देवयज्ञ पृच्छपऋषि ब्रह्मवाद्यभाव्यस्ताव्योपजाय प्रणानि ऋहरोरणयत्
होरावश्यके आसूयुवपिरविलपितृपिचमश्च आनाय्यो नित्ये प्रणाय्यो सम्मतौ पाय्यसान्नाय्यनिकायधाय्यमानः विरनिमाससामिधेनीषु कृतौ कुण्डपायसञ्चाय्यो अग्नौ परिचाय्योपचाय्य समुह्याः चित्याग्निचित्ते च त्रिचौ। एवं खलु अस्मिन्नेव पादे द्वात्रिंशदुत्तरशततमम् इदं सूत्रं भवति। किम् त्रिचौ ततः पूर्वं सद्यः वयं कथितं सूत्रं पठन्तः स्मः, 95तमं सूत्रं पठन्तः स्मः। अतः णुलः पूर्वम् अयम् अत्र अधिकारः भवति इति भावः। तर्हि इतः आरभ्य णुलः प्राक् अस्माभिः ये प्रत्ययैः ये प्रत्ययाः सूत्रैः ये प्रत्ययाः विधास्यन्ते ते प्रत्ययाः कृत्यसंज्ञकाः बोध्याः। तेषां कृत्य इति संज्ञा भवति। कृत्यसंज्ञानां च प्रयोजनम् अस्माभिः असकृतपूर्वं पठितमस्ति। प्रसिद्धं प्रयोजनम् उदाहरणं च तत्र प्रसिद्धं प्रयोजनं तत्र कृत्यानां कर्तरिवा इति पठितम्। एवं खलु इति कश्चन विशेषः प्रकृते भवति। ततः अग्रिमं सूत्रमधुना पठामः। आम्, साक्षात् अव्यवहितं तु अग्रिमं नास्ति, परन्तु चतुर्थाध्यायस्य चतुर्थपादस्य सप्तषष्टितमं सूत्रम् इदानीम् अग्रे उच्यमानं वर्तते। तद् कर्तरि कृत् इत्यस्ति। नाम इदानीम् एते कृतप्रत्ययाः कस्मिन् अर्थे भवन्ति इत्युच्यमानं वर्तते। तर्हि तत्र उच्यते कर्तरि कृत्, नाम कृतप्रत्ययः कर्तरि स्यात् इति प्राप्ते। नाम इदानीं कृत्याः प्रत्ययाः अग्रे पठनीयाः वर्तन्ते, तेषाम् अधिकारः ज्ञातः सम्यक्। अधुना एते कृत्याः प्रत्ययाः तत्र कस्मिन् अर्थे भवन्ति इति अपि ज्ञातव्यं खलु। इति चेत् कर्तरि कृत् इत्यनेन किमुच्यते? कृतप्रत्ययः कर्तरि स्यात् इत्युच्यते। नाम कृतप्रत्ययाः ये सन्ति, कृतप्रत्ययाः के? कृदतिङ्, धात्वधिकारे तिङ्भिन्नाः ये प्रत्ययाः सन्ति तेषां कृत् इति संज्ञा भवति। एवं चेत् एते कृत्यप्रत्ययाः ये सन्ति तेषामपि कृतसंज्ञा अस्ति। परन्तु विशेषेण कृत्सु अपि विशिष्टानां केषाञ्चन प्रत्ययानां कृत्य इति नाम भवति। तर्हि कृतप्रत्ययाः कर्तृर्थे भवन्ति। यथा लकारः कर्तुः अर्थे भवन्ति खलु। लः कर्मणि च भावे च आक्रमकेभ्यः इत्यत्र पठितं खलु। तद्वत् प्रकृते अपि एते कृतप्रत्ययाः कर्तृर्थे भवन्ति, परन्तु तत्र कृत्यप्रत्ययाः ये सन्ति ते कर्तुः अर्थे न भवन्ति। अतः कथयन्नस्ति इति प्राप्ते, नाम प्राप्तिव्याजेन सूत्रं बोधितं। किं? कर्तरि कृत् इति नाम कर्तृर्थे कृतप्रत्ययाः भवन्ति, पुनश्च कृत्यप्रत्ययाः अपि कर्तरिप्रत्यये एव जायेरन् केन? कर्तृकृत् इत्यनेन। यतः कृत्यप्रत्ययाः अपि कृतप्रत्ययाः भवन्ति इत्युक्तं खलु। एवं खलु। यतः कृदतिम् इत्युक्तं तस्मिन् धात्वाधिकारे एव कृत्याः अपि सन्ति, परन्तु विशेषसंज्ञारम्भात् तेषां कृत्यसंज्ञा उच्यते। एवं किल इति प्राप्ते न एते कृत्याः कर्तृर्थे न भवन्ति। यस्मिन् अर्थे भवन्ति, कस्मिन् अर्थे भवन्ति तदग्रे उच्यमानं वर्तते। किं? सूत्रमस्ति अग्रे, तयोरेव कृत्यक्तखलर्थाः इत्यस्ति। एवं खलु। तत्र वयं प्रकृते अष्टाध्यायीं पश्यामश्चेत् तत्र कृत्याः एतदनन्तरं समनन्तरमेव तत्र कृत्याः इति तु यद्यपि एवं प्रथमपादस्थं भवति,
परन्तु कर्तरीकृत् इति दृष्टं खलु अस्माभिः अधुनैव। कर्तरीकृत् इति सूत्रसमनन्तरं भव्यगेयप्रवचनीयोपस्थानीयजन्योपलाव्यापात्या वा इति तृतीयाध्यायस्य चतुर्थपादस्य सप्तषष्टितमं सूत्रं भवति। सम्यक्। अतः तत्रैव अग्रिमं सूत्रं मया उक्तं खलु भव्यगेयप्रवचने। तदनन्तरं लःकर्मणि च भावे च कर्मकेभ्यः ततः अनन्तरं तयोरेव कृत्यकथखलर्थाः। पूर्वं मया कदाचित् उक्तं भावकर्मणोः इत्यनुवर्तते। भावकर्मणोः इति विषयः तु भिन्नः। प्रकृते भावार्थः कर्मार्थश्च लःकर्मणि चाभावे चाकर्मकेभ्यः इत्यतः अनुवर्तते। तद् वक्ष्यते, अग्रे वक्ष्यते, भवतु। तर्हि पदपरिचयम् आदौ अस्य सूत्रस्य वयं तावत् अत्र प्राप्नुमः। तत्र तयोः इति सप्तमी विभक्तेः एकवचनान्तं भवति। तच्छब्दस्य क्षन्तव्यः द्विवचनान्तं भवति। एव इति अव्ययपदं भवति। कृत्यक्तखलर्थाः इति अग्रिमं पदं भवति। कृत्यश्च तश्च खलर्थश्च कृत्यक्तखलर्थाः इत्येवं भवति। वा न वा? अतः एवम् अत्र विग्रहः ज्ञेयः। इतरेतरयोगद्वन्द्वः कृत्यक्तखलर्थाः इत्यत्र भवति। व्याख्याता कथयति। आम्, ततः पूर्वं किमपि उक्तवान् खलु, कर्तरिकृत् इत्यत्रापि उक्तवान् खलु, अर्थनिर्देशोऽयं अर्थस्य निर्देशः क्रियते इति प्राप्त इति कथयति। वक्ष्यमाण कृतसंज्ञकत्वात् तेषां कर्तरि नाम कृत्यादिप्रत्ययानामपि कृतसंज्ञा अस्ति। कर्तरि प्राप्तौ इत्यर्थः। तयोरेव कृत्यक्तखलर्थाः। इतः पठनीयमग्रे। लःकर्मणि च भावे च इति सूत्रोपात्ये भावकर्मणि तच्छब्देन परामृश्येते। एवं खलु इति भावः कथयति। तदाह एते भावकर्मणोरेवेति। एवं खलु मूले उक्तं खलु एते भावकर्मणोरेव स्युः। एते के? कृत्यप्रत्ययः क्तप्रत्ययः कृत्यप्रत्ययाः क्तप्रत्ययः खलर्थाश्च केचन प्रत्ययाः। ये प्रत्ययाः अस्माभिः अग्रे पठिष्यन्ते। सम्यक्। एते भावे कर्मणि च अर्थे भवन्ति। एते भावकर्मणोः एव स्युः। व्याख्याता अग्रे कथयति। न तु कर्तरी इति भावः। कर्तरी न भवन्ति कथयति। वैशेषिकत्वादेव सिद्धे एवकारस्तु त्यदादीनां कृत्यसंज्ञकतया प्राप्तकर्तृर्थकत्वस्य अभावम् अनुवदन् कृत्यसंज्ञया वैशेषिक्या कृत्यसंज्ञायाः अबाधङ्गमयति। नाम तत्र ये कृत्यप्रत्ययाः वर्तन्ते तेषां प्रत्ययानां कृतसंज्ञा अपि अस्ति खलु इत्युक्तं। वा न वा? तर्हि नाम कृत्यप्रत्ययानां कृत्यसंज्ञायां सत्यां भावार्थे कर्मार्थे च विधानं स्यात् यदि सूत्रं तयोः कृत्यक्तखलर्थाः इति स्यात्। कृतसंज्ञापक्षे च पक्षः इति नास्ति, कृत्यानां कृतसंज्ञा अपि अस्ति। कृतसंज्ञायां सत्यां कर्तरि अपि तेषां कृत्यप्रत्ययानां प्रवृत्तिः स्यात् इति भावः। परन्तु कर्तरि तु कृत्यप्रत्ययाः नापेक्षिताः। भावे कर्मार्थे एव एते प्रत्ययाः अपेक्षिताः इति कृत्वैव नाम इति दृढीकर्तुमेव एवकारः सूत्रे गृहीतः वर्तते इति भावः। पुनः पठन्तु पङ्क्तिं। वैशेषिकत्वादेव सिद्धे नाम तयोः कृत्यक्तखलर्थाः नाम इत्येव सूत्रं यदि कुर्मः तयोः कृत्यक्तखलर्थाः एव ग्रहणं न कुर्मः। एवं खलु। एवकारस्तु नाम एवकारः यः वर्तते
सः तु वैशेषिकत्वात् नाम वैशेषिकत्वं नाम तयोः कृत्यर्थः खलर्थः इति सूत्रं यदि आरब्धम् एतद् सूत्रमेव वैशेषिकत्वं भजेत। एवम् आरम्भसामर्थ्यादेव भावकर्मणोः अत्र प्रत्ययः भविष्यति। परन्तु एवकारः यः कृतः सः तु पश्यन्तु किं उक्तवान्, तव्यदादीनां कृतसंज्ञकतया प्राप्तकर्तृर्थकत्वस्य अभावम् अनुवदन् कृत्यसंज्ञया वैशेषिक्या नाम विशेषतया कृत्यसंज्ञा अत्र विहिता वर्तते, कृतसंज्ञायाः अबाधं गमयति। कः अबाधं गमयति? एवकारः अबाधं गमयति। कृतसंज्ञायाः अबाधं गमयति नाम प्रकृते कृत्यसंज्ञायां सत्यां कर्तरि अपि प्रत्ययः न भवति, परन्तु कृत्यसंज्ञया वैशेषिक्या कृतसंज्ञायाः नाम कृतसंज्ञायाः अपि अत्र अबाधः नाम बाधः न भवति, कृतसंज्ञा अपि एतेषां भवत्येव। कृतसंज्ञा च कृत्यान्तानामपि अपेक्षिता। अतः कृत्यान्तानां कृतसंज्ञायाः अबाधकत्वमपि एतेन एवकारेण गम्यते। यतः कृत्यान्तानां यदि कृतसंज्ञा न स्यात् तर्हि कृत्तद्धितसमासाश्चेत्यनेन प्रातिपदिकत्वं कृत्यान्तानां न स्यात्, तेन सुबुतुपत्तिः न स्यात्, इष्टानि रूपाणि न लभ्येरन्। अतः कृत्यान्तानां कृतसंज्ञा अपि अपेक्षिता, नाम कृत्यप्रत्ययानां कृतसंज्ञा अपि अपेक्षिता, कृत्यसंज्ञा तु अस्ति एव इति भावः। इति कश्चन विशेषः अत्रत्यः भवति। अद्यतनपाठे वयम् एतावन्तम् एव विशेषमत्र पठन्तः स्मः। अग्रिमं पाठम् आदाय अग्रिमं विषयमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य प्रथम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।